आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं दशलिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं षड्मेव च सप्तमं विघ्नराजेन्द्रं च दुर्गमणगताष्टकं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशजानः द्वादशेतानि नामानि त्रिसन्ध्यानि पठेन न च विघ्नमयं तस्य सर्वसिद्धिं गणं प्रभो विद्यार्थी लप्ते विद्यां धनार्थी लप्ते धनां पुत्रार्थी लप्ते पुत्रान् मोक्षार्थी लप्ते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धि च लभते नाकसञ्चय अष्टभ्यो ब्राह्मणवेश्य लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसाद।